श्री अंगारकस्तोत्रम्। अंगारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युत्प्रभो वृणकरः कामदो धनहृत्कुजः श्यामगानप्रियो रक्त वस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावरोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यापथे सततं नरः ऋणं तस्य दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोतु विपुलं स्त्रियं चैव मनोरमाम् वंशोद्योतकरं पुत्रं लभते नात्र संशया योर्चयेद्यन्नि भौमस्य मङ्गलं बहुपुष्पकै सर्वाः नश्यति पीडा च तस्य गृहकर्ता ध्रुवम् सर्वाः नश्यति पीडा च तस्य गृहकृता ध्रुवम् इति श्री अंगारकस्तोत्रं सम्पूर्णम्।